संस्कृत शिक्षा विभाग राजस्थानम भवताम सर्वेषां स्वागतम करोति। व्याकरण कौमुदी प्रथमो भाग प्रवेशिका संस्कृत प्रथम पत्रम नवमी कक्षाया पुस्तकमस्ति। प्रस्तुतीकरण अहम दिनेश शर्मा वरिष्ठ अध्यापक राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय लंबा जाटान। अद्य वयम् अच संधि विषय पठिष्यामः। संधेर नाम अस्ति अच संधि। तत्र प्रथम सूत्रम अस्ति इको यणचि। किमस्ति इको यणचि? इकः स्थाने यण स्यात् अचि संहिताया विषये प्रत्यस्ति सूत्रस्य। इकः स्थाने यण स्यात् अचि संहिताया विषये। इक इति प्रत्याहार, इक प्रत्याहार भवति। इक अर्थात ई उ रि ऋ, यण य व र ल। इक ई उ रि ऋ, यण य व र ल वर्णा भवन्ति। अचि परे अर्थात अच अर्थात अ ई उ रि ऋ ए ओ ऐ औ। अच अर्थात अचि परे अच अ ई उ रि ऋ ए ओ ऐ औ वर्णा भवन्ति। वर्णानाम अतिशय सन्निधि विषय इक स्थाने यण भवति अच परे। अर्थात वर्णानाम अतिशय सन्निधि विषय इक स्थाने यण भवति अच परे। शुद्धिपाश्य शुद्ध्युपाश्य शुद्धि धन उपास्य इत्यत्र तस्मिन् इति निर्दिष्टे पूर्वस्य स्थाने अनन्तरम् इति सूत्रद्वय सहकारेण इको यणचि इति सूत्रेण धकारात् परस्य ई स्थाने ये कृतः तत धि इत्यस्य स्वर ई स्थाने इको यणचि इति सूत्रेण ये कृतः अनचि च इति सूत्रेण ध इत्यस्य विकल्पेन द्वित्वकृते तथा शुध ध य धन उपास्य भवति। अनचिच्य विकल्पेन धकारस्य द्वित्व धकारकृते जलाम जस जसि इति सूत्रेण पूर्व धका ध इत्यस्य जसत्वेन द कृते। जलाम जस जसि इति सूत्रेण पूर्व धकारस्य धकारे कृते शुध ध य उपास्य शुध ध य धन उपास्य भवति। अलो अन्त्य इति सूत्र सहायतया संयोगान्त श्लोप इत्यनेन सूत्रेण अन्त्यस्य यकारस्य लोपः प्राप्ते यणय प्रतिषेधो वाच्य इति वार्तिके निषेध करते हैं। ते शुद्ध्युपास्य इति रूपं सिद्धं भवति। द्वितीयं च अनचि च इति सूत्रेण द्वित्वाभावपक्षे शु त य धन उपास्य द्वित्वम् अत्र न भवति। अञ्चिच्य इति सूत्रेण अत्र द्वित्व न करोति। अञ्चिच्य सूत्रे सूत्रस्य अभावे शुद्ध्युपास्य इति रूपं सिद्धं भवति। शुद्ध्युपास्य परीक्षायां वयं कथं लिखामः? शुद्धिधन उपास्य इत्यत्र तस्मिन् इति निर्दिष्टे पूर्वस्य स्थाने अन्तरम् इति सूत्रद्वयसहकारेण इको यणचि इति सूत्रेण धकारात् परस्य ई स्थाने य कृतः शुध य धन उपास्य इति जाते। अनचि च इति सूत्रेण ध इत्यस्य विकल्पेन द्वित्वे कृतः शुध ध य धन उपास्य इति स्थिते जलाम जस जसि इति सूत्रेण पूर्व ध इत्यस्य जसत्वेन दे कृत सु द ध य धन उपास्य अलो अन्त्यस्य इति सूत्र सहायतया संयोगान्तस्य लोपः इत्यनेन सूत्रेण अन्त्यस्य यकारस्य लोपे प्राप्ते यणः प्रतिषेधो वाच्य इति वार्तिके निषेधे कृते शुद्ध्युपास्य सिद्धम्। अनचि च इति सूत्रेण द्वित्वाभावपक्षे शु ध य
तन उपास्य शुद्ध्युपास्य इति द्वितीयं रूपं सिद्धं भवति। अस्तु, धन्यवाद।